संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम तृतीय विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी हम तृतीय विभक्ति के बारे में और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। पूर्वं वयं तृतीय विभक्ति विषये पठितवन्तः। तृतीय विभक्ति विषये तत्र एकवचनानि बहुवचनानि अपि वयं रूपाणि ज्ञातवन्तः। यथा शिक्षकः वाक्यैः अर्थं बोधयति, धीवराः जालैः मत्स्यं गृह्णन्ति। वयं अंगुलिभिः वस्तु गृह्णीमः। एतादृशानि वाक्यानि वयं वक्तुं शक्नुमः किम्? हाँ, आरम्भं कः करोति? हस्तमुपरि करोतु। भवती वदति वा? हाँ। सैनिकाः खड्गैः युद्धं कुर्वन्ति। समीचीनम्। अहं दन्तैः चर्वामि। उत्तमम्। धेनुः पादैः चलति। समीचीनम्। भक्तः पुष्पैः पूजयति। कर्मकरः मार्जनीभिः मार्जयति। अहं दण्डेन दर्शयामि। अत्र दण्डः साधनमस्ति। क्रियायाः साधनत्वेन यदा प्रयोगः भवति तदा तृतीया विभक्ति भवति। यथा अहं छुरिकया फलं कर्तयामि। फलकर्तनस्य साधनं छुरिका, अतः तत्रापि तृतीय। अहं लेखन्या लिखामि। अत्र लेखनक्रियायाः साधनम् अपि लेखनी, अतः तृतीय भवति। वयम् एवं साधनशब्दस्य तृतीय विभक्ति भवति इति ज्ञातवन्तः। अहं देहल्याः आगतवान्। अहं रेलयानेन देहल्याः आगतवान्। मन्त्रिणः विमानेन प्रयाणं कुर्वन्ति। रेलयानं, विमानम् इत्यादि अपि साधनं। तर्हि साधनवाचक शब्दस्य अपि तृतीय विभक्तिः भवति। इदानीं चित्रसहाय्येन वयम् एकम् अभ्यासं कुर्मः। विमानं, जनाः सञ्चरन्ति। जनाः विमानेन सञ्चरन्ति। विमानानि। जनाः विमानैः सञ्चरन्ति। अहं प्रश्नं करोमि इदानीम्। अहं यदा विमानम् इति वदामि पुनः प्रश्नं करोमि, विमानानि वदामि पुनः प्रश्नं करोमि, तदा भवन्तः वाक्यानि वदन्ति। विमानं, जनाः केन सञ्चरणं कुर्वन्ति? विमानैः। जनाः कैः सञ्चरन्ति? लोकयानं, जनाः गच्छन्ति। जनाः केन गच्छन्ति? लोकयानानि, लोकयानैः। जनाः कैः गच्छन्ति? प्राचीनाः गच्छन्ति स्म। नौका, प्राचीनाः नौकया गच्छन्ति स्म। प्राचीनाः कया गच्छन्ति स्म? प्राचीनाः काभिः गच्छन्ति स्म? द्विचक्रिका। बालकाः अटन्ति। बालकाः कया अटन्ति? द्विचक्रिकाः। बालकाः काभिः अटन्ति?
त्रिचक्रिका पर्यटकाः विहरन्ति पर्यटकाः कया विहरन्ति पर्यटकाः त्रिचक्रिकया अटन्ति पुनः वदन्तु त्रिचक्रिकाः पर्यटकाः काभिः अटन्ति वयं जलम् उष्णं कुर्मः वयम् अग्निना जलम् उष्णं कुर्मः मणिः मणिना वयम् अलङ्करणं कुर्मः तन्तुः अहं तन्तुना बन्धनं करोमि अहं शब्दं लिखामि अग्निः अग्निना मणिः वदन्तु तन्तुः इकारांत पुल्लिंग शब्दे तृतीया विभक्ति रूपम एवं भवति एकवचने अग्निना बहुवचने अग्निभिः अहम एकवचन रूपम वदामि भवन्तः बहुवचन रूपाणि वदन्तु अग्निना अग्निभिः वदन्तु मणिना तन्तुना इदानीं वयम् एतानि रूपाणि ज्ञातवन्तः इतः परम् अहं शब्दं वदामि भवन्तः रूपाणि वदन्तु इदानीम् एवं कुर्मः गणद्वयं कुर्मः एकः गणः एकवचन रूपाणि वदति अन्यः अपरः गणः बहुवचन रूपाणि वदति यथा अहं वदामि मुनिः एषः गणः वदति मुनिना एषः गणः वदति मुनिभिः समीचीनम् मुनिः मुनिना कपिः सेनापतिः सेनापतिना पटुः पटुना बिन्दुः बिन्दुना धातुः धातुना अब आप जान गए होंगे कि इकारांत पुल्लिंग शब्दों का तृतीय विभक्ति एक वचन रूप कविना हरिणा ऐसे होते हैं और उकारांत पुल्लिंग शब्दों का शंभुना साधुना ऐसे होते हैं सज्जनाः नीत्या व्यवहरन्ति माता प्रीत्या वार्तालापं करोति लेखकः कृत्या प्रसिद्धिं प्राप्नोति अहं शब्दं लिखामि कृतिः कृत्या तथैव एतस्य बहुवचन रूपं कृतिभिः कृतिः कृत्या कृतिभिः इदानीम् अहं
कतिचन शब्दान् वदामि, भवन्तः एकवचन रूपाणि बहुवचन रूपाणि च वदन्तु। नीतिः, नीत्या नीतिभिः, स्मृतिः, स्मृत्या स्मृतिभिः, जातिः, जात्या जातिभिः, व्यक्तिः, व्यक्त्या व्यक्तिभिः, मतिः। मत्या मतिभिः। एवमेव ऋकारान्त शब्दानामपि रूपं भवति, यथा पिता, पित्रा, पितृभिः। माता, मात्रा, मातृभिः। एवं भवति। इदानीं सर्वेषां शब्दानां वयं तृतीया विभक्ति रूपाणि ज्ञातवन्तः। सह प्रयोगे अपि तृतीया विभक्तिः भवति इति भवन्तः जानन्ति एव। अहम् इदानीं चित्रं प्रदर्शयामि, सः उपयुज्य वयं वाक्यानि वदामः। ऋषिः शिष्यैः सह ध्यानं करोति। ऋषिः कैः सह ध्यानं करोति? ऋषिः शिष्यैः सह ध्यानं करोति। शिक्षकः छात्रैः सह चर्चां करोति। शिक्षकः कैः सह चर्चां करोति? शिक्षकः छात्रैः सह चर्चां करोति। अहं वक्त्रा सह सम्भाषणं करोमि। अहं वक्तृभिः सह सम्भाषणं करोमि। नायिका अभिनेत्रा सह सम्भाषणं करोति। नायिका अभिनेत्रीभिः सह अपि सम्भाषणं करोति। इदानीं सूच्यशब्दानां साहाय्येन वयम् एकम् अभ्यासं कुर्मः। अत्र शब्दः अस्ति, सः अतिथिः वार्तालापं करोति। सः अतिथिना सह वार्तालापं करोति। सः अतिथयः सह वार्तालापं करोति। सः अतिथिभिः सह वार्तालापं करोति। इदानीम् अहं शब्दं सूचयामि, भवन्तः वाक्यानि वदन्तु। सः कविः उपविशति। कविना सह उपविशति। सः कवयः सह उपविशति। सः कविभिः सह उपविशति। सः व्यक्तिः सह चर्चां करोति। सः व्यक्तिना सह चर्चां करोति। सः व्यक्तयः सह चर्चां करोति। सः व्यक्तिभिः सह चर्चां करोति। सः गच्छति। गुरुः। सः गुरुना सह गच्छति। गुरवः। सः गुरुभिः सह गच्छति। सः क्रीडति। शिशुः। सः शिशुना सह क्रीडति। शिशवः। सः शिशुभिः सह क्रीडति। सः भ्रमति। बन्धुः। सः बन्धुना सह भ्रमति। बन्धवः। सः बन्धुभिः सह भ्रमति। सः तरति। पटुः। सः पटुना सह तरति। पटवः। सः पटुभिः सह तरति। इदानीं सः इत्यस्य उपयोगं कृत्वा वाक्यानि वदामः। तत्र तृतीया विभक्ति बहुवचन रूपाणि भवेयुः। वदन्ति कः भवति? सेनापतिभिः सह सैनिकाः गच्छन्ति। नर्तकीभिः सह सख्या नृत्यन्ति। शिशुः भ्रातृभिः सह क्रीडति। अनन्तरं कः? अहं सोदरैः सह चर्चां करोमि।
राधा सखिभिः सह गच्छति। बालकः शिक्षकैः सह चर्चां करोति। पुनः एकवारं। बालकः शिक्षकैः सह चर्चां करोति। हा। अहं कार्यकर्तृभिः सह कार्यं करोमि। रामः राक्षसैः सह युद्धं करोति। गृहस्थः अतिथिभिः सह भोजनं करोति। राजा कविः सह कालं यापयति। राजा कविभिः सह कालं यापयति। राजा कविभिः सह कालं यापयति। अहं सर्वैः सह तिष्ठामि। शिष्यः गुरुभिः सह पठति। बालिका भगिनीभिः सह गच्छति। अहं मित्रैः सह क्रीडामि। सह इस अव्यय का प्रयोग करने से पहले तृतीया विभक्ति का प्रयोग होता है, जैसे माता पुत्रैः सह उपविशति। ऋषिः शिष्यैः सह ध्यानं करोति। इदानीं वयमेकं सुभाषितं शृणुमः। उद्योगिनं पुरुषसिंहम् उपैति लक्ष्मीः। उद्योगिनं पुरुषसिंहम् उपैति लक्ष्मीः। दैवेन देयमिति का पुरुषाः वदन्ति। दैवेन देयमिति का पुरुषाः वदन्ति। दैवं निहत्य कुरु पौरुषम् आत्मशक्त्या। दैवं निहत्य कुरु पौरुषम् आत्मशक्त्या। यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। उद्योगिनं पुरुषसिंहम् उपैति लक्ष्मीः। दैवेन देयमिति का पुरुषाः वदन्ति। दैवं निहत्य कुरु पौरुषम् आत्मशक्त्या। यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। एतस्य सुभाषितस्य अर्थः एवमस्ति यत् यः जनः परिश्रमं करोति सः एव धनधान्यं सम्पदः च प्राप्नोति। तस्य समीपे स्वयं लक्ष्मीः आयाति। सर्वमपि भाग्येन एव प्राप्यते इति तु कापुरुषाः वदन्ति। ये परिश्रमं कर्तुं न इच्छन्ति तादृशानां तद्वचनम्। अतः अस्माभिः
पूर्णशक्त्या परिश्रमः करणीयः। यदि परिश्रमे कृते अपि कार्यं न सिद्ध्यति तत्र कः दोषः इति सुभाषितकारस्य वचनम्। अतः अस्माभिः परिश्रमशीलैः भवितव्यम् इति। सुभाषित का अर्थ उद्योगी अर्थात परिश्रमी व्यक्ति के पास संपदा स्वयं आती है, भाग्य ही सब कुछ है, ऐसा कायर पुरुष कहते हैं। भाग्य को छोड़ आत्मशक्ति के द्वारा परिश्रम करो। यदि यत्न करने पर भी कार्य सिद्ध ना हो तो इसमें क्या दोष है? अहम इदानीम एकां कथां कथयामि, सावधानेन शृण्वन्तु। कस्मिंश्चित् ग्रामे एकः वणिक् आसीत्। सः अत्यन्तं कृपणः। सः एकदा पार्श्वस्थं नगरं गतवान्। सः तत्र वाणिज्येन 4,000 रूप्यकाणि सम्पादितवान्। सः स्वग्रामं प्रति आगतवान्। यदा तेन स्वकोशः दृष्टः तदा तत्र तस्य धनस्यूतः एव न आसीत्। सः सम्यक् स्मृतवान् यत् तस्य ग्रामप्राप्तिपर्यन्तं तस्य धनस्यूतः कोशे एव आसीत्। अतः सः एकम् उपायं कृतवान्। सः ग्रामप्रमुखसमीपं गतवान्, वृत्तान्तं निवेदितवान् च। सः ग्रामप्रमुखम् उक्तवान् यत् एतस्य विषये घोषणा कारणीया। ग्रामप्रमुखः तस्य वचनं श्रुत्वा ग्रामे सर्वत्र डिण्डिं घोषं कारितवान् यत् यः धनस्यूतम् अन्विष्य एतस्य स्वामिने ददाति तस्मै 400 रूप्यकाणि पारितोषिकानि दीयन्ते इति। सौभाग्येन एका वृद्धा तं धनस्यूतं प्राप्तवती आसीत्। वृद्धा धनस्यूतं प्राप्य चिन्तितवती, यदि एतस्य धनस्यूतस्य विषये अहम् अन्यं कञ्चित् वदामि तर्हि मया चौर्यं कृतम् इति जनाः चिन्तयिष्यन्ति। अतः सा तदानीम् एव घोषणां श्रुतवती। घोषणाश्रवणानन्तरं सा निश्चिन्ततया ग्रामप्रमुखस्य समीपं गतवती। धनस्यूतं ग्रामप्रमुखाय समर्पितवती। अपि च उक्तवती, एतं धनस्यूतम् अहं न उद्घाटितवती एव, अतः अत्र किमस्ति इति भवान् अभिज्ञाय एतस्य धनस्वामिने भवान् स्यूतम् अर्पयतु। ग्रामप्रमुखः सेवकम् आदिष्टवान् तम् आह्वयतु इति। सेवकः गत्वा तम् आहूतवान्। यदा सः एतां वार्तां ज्ञातवान् तदा सः सन्तोषेण धावन् आगतवान्। ग्रामप्रमुखः तस्मै धनस्यूतं प्रत्यर्पितवान्। अनन्तरम् उक्तवान्, इदानीं भवान् एतस्यै धन्यवादम् अर्पयतु, अपि च एतस्यै भवान् 400 रूप्यकाणि ददातु इति। वणिक् चिन्तितवान्, इदानीं तु मया मम धनं प्राप्तमेव, अतः 400 रूप्यकाणि किमर्थं मया दातव्यानि? अतः सः एकम् उपायं चिन्तितवान्। सः सर्वेषां पुरतः धनस्यूतम् उद्घाट्य रूप्यकाणि गणितवान्। तत्र रूप्यकाणि गणयित्वा सः उक्तवान्, अत्र तु 400 रूप्यकाणि एव सन्ति, मम समीपे तु 400 अधिक 400 रूप्यकाणि आसन्, अतः एषा वृद्धा स्वयमेव स्वस्य पारितोषिकानि स्वीकृतवती अस्ति। एतां वार्तां श्रुत्वा वृद्धा आश्चर्यचकिता। सा उक्तवती, नैव, अहं तु रूप्यकाणि न निष्कासितवती एव। अतः
मम अत्र न कोऽपि दोषः। ग्रामप्रमुखः तु ज्ञातवान् एषः वणिक् शठः धूर्तः च, अतः सः उक्तवान् यत् अद्य ममापि धनस्यूतः नष्टः। तत्र तु 400 रूप्यकाणि एव आसन्, अतः एषः धनस्यूतः मम एव। भवान् एतस्य स्वामी न, एतस्य स्वामी अहमेव इति उक्त्वा सः स्वयं धनस्यूतं स्थापितवान्। स्वीयया दुराशया प्राप्तमपि धनं पुनः हस्तच्युतं ज्ञात्वा सः लुब्धः वणिक् विलापमेव अकरोत्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक